तुल्यं रामनामवरानने चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसामागनाशनम् नीलोत्पलश्यामं रामं राजीवलोचनम् जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासितोणतनुर्वाणा पाणिन्नक्तञ्चान्तकम् स्वलीलराजरत्रातुं आविर्भूतमजं विभुं राम रक्षां कटे प्रागं पापघ्निं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्ययो दृशो पातु विश्वामित्रप्रियश्रुति प्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं वरदवन्दितः कर्णौ दिव्यायुधं पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिं पातु हृदयं जामदग्निजित् मध्यं पातु करध्वंसी नाभिं जाम्बोलाश्रयः सुग्रीवेशं कटिपातो सखिनी हनुमन्प्रभो पुरो रघुत्तमं पातो रक्षकुलविनाशकुलम् जानुनी सेतुकृत्पातो जङ्घेदशमुखान्तकः पादो विभीषणश्चेदं पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाय सुकृते पठेत् सचिराय सुखी पुत्री विजयी विनयी भवेत् पातालभूतलो व्योमाचारिणश्छद्मचारिणः न दृष्टमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगद्वेत्रैकमन्त्रेण रामनामाभिरक्षितम् यः कण्ठे धारयेत् तस्य गणसा सर्वसिद्धयः वज्रपञ्चरनामेदं यो रामकवचं स्मरेत् अव्याहतात् सर्वत्र लभते जयमङ्गलम् आदिश्रवान् यथा स्वप्ने रावणः तथा लिखितवान् प्रातः प्रबुद्धो बुधघोषितः आरामन्त्रवृक्षाणां विरामस्य कलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् प्रभुः करुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो क्षीरकृष्णाजिनाम्बरौ फलमूलाशिनो दान्तो तापसो ब्रह्मचारिणौ पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणौ शरणो सर्वसत्तानां श्रेष्ठो सर्वधर्मनिष्ठुताम् रक्षकुलयंस्कारो त्रायेत्वान्नो रघोत्तमो आप्तसत्यधनुषा विशुश्रुषा वक्षया शुभलक्ष्मणसन्निधिनो रक्षणाय मम रामलक्ष्मणा भवतः गच्छता सन्नतं कवची खड्गी चापबाणो